श्रीगणपत्यथर्वशीर्षं हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः। निच्रिद्गायत्री छन्दः, गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मम् दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी। नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी।
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दित यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमीष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनतेह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्य मूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्वकृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरजोचिषमम्बुजाक्ष्यं सौदामनीविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्द तार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः बृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विस्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्म विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो
तृष्णां सदा कुणुहि मे भवजाम्भवारे। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं। ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौ मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः, निच्रिद्गायत्री छन्दः, गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मम् दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतुवः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पदसुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराट भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दित यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमीष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनतेह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्यमूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्वकृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरजोच्यशमम्बुजाक्ष्यं सौदामनीविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्दतार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः वृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विश्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्मा विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो
तृष्णां सदा कुणुहि मे भवजाम्भवारे। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं। ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौ मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः। निच्रिद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतुवः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां श्रीराम्बुराश्यादि विराट भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्य दुःख स्थितिदारकाभ्यां दयैव दूरीकृत दुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दिता यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमीष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनते ह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्य मूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्व कृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरचोच्यशमम्बुजाक्ष्यं सौदामनीविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्दतार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः बृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विश्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्मा विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो
तृष्णां सदा कुणुहि मे भवजाम्भवारे। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं। ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः। सैषा गणेश विद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मम् दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतुवः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादि विराट भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां
नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दित यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमिष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनतेह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्यमूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्वकृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरजोचिषमम्बुजाक्ष्यं सौदामनीविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्दतार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः वृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विश्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्मा विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो
तृष्णां सदा कुणुहि मे भवजाम्भवारे। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं। ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतुवः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दिता यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमीष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनते ह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्य मूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्वकृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरचोच्यशमम्बुजाक्ष्यं सौदामणिविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्दतार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः बृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विश्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्म विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो
तृष्णां सदा कुणुहि मे भवजाम्भवारे। हरिः ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः। गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मम् दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतुवः पीतकौशेयकान्तं शङ्खचक्रगदा पद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघलचपलवर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्चविंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां श्रीराम्बुराश्यादि विराट भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीया यशोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुस्तोत्रम्। ॐ नमः पुण्डरीकाक्ष बाह्यान्तः शौचदायिने सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् नमामि ते पदद्वन्द्वं सर्वद्वन्द्वनिवारकं निर्द्वन्द्वया धिया विष्णो जिष्णादिसुरवन्दित यमस्तोतुं नाधिगच्छन्ति वाचो वाचस्पतेरपि तमिष्टेक इह स्तोतुं भक्तिरत्र बलीयसी अपि यो भगवानीशो मनः प्राचामगोचरः समादृशैरल्पधीभिः कथं स्तुत्यो वचः परः यमवाचो न विशन्तीशं मनतेह मनोनयं मनो गिरामतीतं तं कः स्तोतुं शक्तिमान् भवेत् यस्य निश्वसितं वेदाः सषड्पङ्क्तपदाक्रमाः तस्य देवस्य महिमा महान् कैरवगम्यते अतन्द्रितमनो बुद्धीन्द्रियायं सनकादयः ध्यायन्तोऽपि हृदाकाशे न विन्दन्ति यथार्थतः नारदाद्यैर्मुनिवरे राबालब्रह्मचारिभिः गीयमान चरित्रोऽपि न सम्यग्योऽधिगम्यते तं सूक्ष्मरूपमजमव्यमेकमाद्यं ब्रह्माद्यगोचरमजेयमनन्तशक्तिं नित्यं निरामयममूर्तमचिन्त्यमूर्तिं कस्त्वां चराचर चराचर भिन्न वेत्ति एकैकमेव तव नाम हरेन्मुरारे जन्मार्जिताघमघिनां च महापदाढ्यं दद्यात् फलं च महितं महतो मखस्य जप्तं मुकुन्द मधुसूदन माधवेति नारायणेति नरकारणवतारणेति दामोदरेति मधुहेति चतुर्भुजेति विश्वम्भरेति विरजेति जनार्दनेति क्वास्तिह जन्म जपतां क्वकृतान्तभीतिः ये त्वां त्रिविक्रम सदा हृदि शीलयन्ति कादम्बिनीरुचिरचोच्यशमम्बुजाक्ष्यं सौदामनीविलसितान् शुकवैतमूर्ते तेऽपि स्पृशन्ति तव कान्तिमचिन्त्य रूपां श्रीवत्सलाञ्छन हरेच्युतकैटभारे गोविन्दतार्क्षरथ केशव चक्रपाणे लक्ष्मीपते दनुजसूदन शार्ङ्गपाणे त्वद्भक्तिभाजिन भयं क्वचिदस्ति पुंसि येरर्चितोऽसि भगवस्तुलसी प्रसूनेर्दूरीकृतेण मदशौरभदिव्यगन्धेः तानर्चयन्ति दिवि देवगणः समस्ता मन्दारदामभिरलं विमलस्वभावान् यद्वाचि नाम तव कामदमब्जनेत्र यच्छोत्रयोस्तव कथा मधुराक्षराणि यच्चित्तभीत्तिलिखितं भवतोऽस्ति रूपं निरूपभूपपदवी न हि तैर्दुरापा ये त्वां भजन्ति सततं भुविशेषशायीं स्ताच्छीपते पितृपतीन्द्रकुबेरमुख्याः वृन्दारका दिवि सदैव सभाजयन्ति स्वर्गापवर्गसुखसन्ततिदानदक्ष ये त्वां स्तुवन्ति सततं दिवि तान् सुवन्ति सिद्धाप्सरोमवर्णा लसदब्जपाणे विश्राणयत्यखिलसिद्धिदको विना त्वां निर्वाणचारुकमलां कमलायताक्ष त्वमहंसि पासि सृजसि क्षणतः स्वलीया लीलावपुरधर विरञ्चिनताङ्घ्रियुग्मा विश्वं त्वमेव परविश्वपतिस्त्वमेव विश्वस्य बीजमसि तत्प्रणतोऽस्मि नित्यं स्तोता त्वमेव दनुजेन्द्ररिपोस्तुतिस्त्वं स्तुत्यस्त्वमेव सकलं हि भवानि हैकः त्वत्तो न किञ्चिदपि भिन्नमवैमि विष्णो तृष्णां सदा कुणुहि मे भवजाम्भवारे।